Nita, you can जी get started, please. हरि ही ओम श्री गुरुभ्यो नमः श्री कृष्णाय नमः. थैंक यू एवरीवन फॉर जॉइनिंग. सो टुडे वी विल बी डूइंग राउंड रॉबिन चैंटिंग ऑफ चैप्टर 5. सो इफ एनीवन वांट्स टू वॉलंटियर फॉर द ध्यान श्लोकास एज वेल. कुसुम जी आर यू ऑनलाइन? या आई एम ऑनलाइन. या डू यू वांट टू स्टार्ट विद द ध्यान श्लोकास एंड देन कंटिन्यू विद योर्स? या आई कैन. थैंक यू. थैंक यू. ओम श्री परमात्मने नमः. हरि ही ओम श्री गुरुभ्यो नमः. श्री कृष्णाय नमः. नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोक नमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशं वंदे भवग्नम् अमरासुरसिद्धवंद्यं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. कर्मसन्यासयोगः. ओं श्री परमात्मने नमः. अथ पञ्चमोऽध्यायः कर्मसन्यासयोगः. अर्जुन उवाच सन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं. श्रीभगवानुवाच सन्न्यासकर्मणयोग कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. ज्ञेयः सकाक नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते. साङ्ख्ययोगौ पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितं स्थितः सम्यक् उभयोर्विदते फलं तत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति. संन्यासस्तु महाबाहो दुःखम् आप्तुम् योगतः योगयुक्तो मुनिर्ब्रह्म न चरेणाधिगच्छति. योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो न विभद्यते. सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशी नवद्वारे पुरे देहे नैव कुर्वन् न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः.
ज्ञानेन तु तदज्ञानम् येषां नाशितमात्मनः तेषाम् आदित्यवज्ञानम् प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः स्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पण्डिता समदर्शिनः इहैव तैर्चित् सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः न प्रह्य प्रियं प्राप्यं नोद्विजेत् पाप्या चाप्रियं स्थिरबुद्धिर्सम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्वर्पशेष्व सक्तात्मा विन्दत्यात्मानि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखं क्षयम् अश्रुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारात्मः तथान्तर्ज्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैतायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यत चेतसाम् अभीतो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शन् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपस्सां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मा शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे संन्यासयोगो नाम पञ्चमोऽध्यायः नमस्कार सो थैंक यू एनीवन वांट्स टू चैंट एनी ऑफ द अदर श्लोकास और एनी डाउट्स Neetaji, just a last thing on the slide. Adu karma sanyasa yoga antu bardilla, sanyasa yoga antu bardadu. So maybe that just needs a bit of a correction. Okay. Yes. So. Even in the introduction, I think, just have a look. I think. Yeah. It has to be karma sanyasa. Yeah? Okay. Yeah. So, yeah. It's actually in most of the books, it is written only as the sanyasa yoga. Only in Puttige Matha, this one, it is Karma Sanya, it's written as Karma Sanyasa Yoga. So I think both can be used.
Okay. All right. Okay. Thanks. Okay. So if there are no further questions or doubts, then we will close by saying Shri Krishna Arpanamastu. Shri Krishna Arpanamastu. Shri Krishna Arpanamastu.